इस मंत्र को सुनकर छोड़ दें, आपका शत्रु सब दिन खटिया पर सड़ता रहेगा। जी हाँ भक्तों, यानी इधर आप इस मंत्र को सुनेंगे, उधर आपका शत्रु अपने पाप कर्म का सजा भुगतने लगेगा। अगर कोई दुश्मन आपका जीना दूभर कर दिया हो, आपको गरीब समझकर सता रहा हो, तो उस दुश्मन को आप इस मंत्र उच्चारण को सुनकर परास्त कर सकते हैं। भक्तों, इस मंत्र का प्रभाव कुछ इस प्रकार होगा। पहले उसे हनुमान जी आपसे दोस्ती करने की सद्बुद्धि देंगे और वो आपसे दोस्ती करने के लिए खुद चलकर आएगा। यदि वो ऐसा नहीं करता है तो आप समझें कि वो बहुत बड़ी सजा भुगतने वाली कतार में खड़ा है। इस मंत्र को सुनते ही उसकी सजा भुगतने की प्रक्रिया चालू हो जाएगी। भक्तों, बस आप इस मंत्र को 108 बार सुने। हनुमान जी के इस मंत्र उच्चारण को सुनने से शत्रु बाधा नष्ट होने के साथ साथ धन वृद्धि होने के नए रास्ते बनते हैं। इसमें कोई संशय नहीं है भक्तों, क्योंकि मंत्र जाप और मंत्र उच्चारण सुनने में बहुत शक्ति होती है। भक्तों, इस मंत्र उच्चारण को सुनते समय सच्ची श्रद्धा से प्रभु श्री राम और हनुमान जी को याद करते हुए शत्रु से मुक्ति एवं सभी मनोकामना की पूर्ति करने के लिए विनती करते रहें। इस मंत्र ध्वनि को पूरा 108 बार सुने। भक्तों, ये बहुत ही पावरफुल मंत्र है। बीच में मंत्र को सुनना जानबूझकर बंद ना करें। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय राम सेवकाय राम भक्ति तत्पराय राम हृदयाय लक्ष्मण शक्ति भेद निवारणाय लक्ष्मण रक्षकाय दुष्ट निबर्हणाय रामदूताय स्वाहा। अगर आप इस पावरफुल मंत्र उच्चारण को नियमित रूप से प्रतिदिन सुनते हैं या फिर सुबह हनुमान जी की पूजा करते समय खुद 108 बार इस पावरफुल मंत्र का उच्चारण करते हैं तो शत्रु बाधा खत्म होने के साथ साथ आर्थिक स्थिति मजबूत होगी और आपके ऊपर बालाजी की कृपा हमेशा बनी रहेगी। भक्तों, अगर आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके।